Jamuna Godavari Narmada Kaveri Sarayu Mahendra शरणागती Shipra Bhagwati Madhuri Gandaki कुर्वन्तु ते मङ्गलम्। कुर्वन्तु ते मङ्गलम्। शङ्करी सर्वमाता दुर्गा श्यामा सुभद्रा भृतिकमला रेवती उर्मिणीतं रम्भा मेना चतुरा वैष्णवी देवमाता सर्वाजभ्या प्रसन्ना सकलभयहरा कुर्वन्तु ते मङ्गलम्। कुर्वन्तु ते मङ्गलम्। सद्य भारत संक्रान्ति सर्वदुःख विनाशिनी सुवर्णा मुखदा गंगा गंगे भगवती पाप पाप कर्माहं पापात्मा पापसम्भव कालीमानं पुनर्दरिकाख्य सर्वपाप हरिम् अपवित्रपवित्रवा सर्वावस्थानगतो न स्मरे पुण्डरीकाक्ष स्वभस्यतान् शुचि नमः पुण्डरीकाक्षाय नमः। ओम विष्णुआत्मने नमः। ओम विष्णुआत्मने नमः। ओम विष्णु जीवात्मने नमः। ओम विष्णु परमात्मने नमः। ओम आसनमन्त्रस्य पूर्वगा दीप्यं आकाशव्यं प्रत्यभं आसने उपवेशने योगं आत्मा कमलासन। ओम कम नमः कम नमः कम नमः कम नमः ओम नमः चंग नमः चंग नमः चंग नमः चंग नमः यंग नमः चंग नमः चंग नमः चंग नमः चंग नमः चंग नमः कम नमः कम नमः चंग नमः चंग नमः चंग नमः चंग नमः नीलानंदरत्न भीमारत्न नीलानंदरत्न भीमारत्न देवता पृथ्वी बीज आकाश शक्ति अंतरिक्ष तिलक आसने उपवेशने विनियोग नमः पृथ्वीतया धृतालोका देवीत्वं। विश्वनां घृतं चञ्चधारय मां नित्य पवित्र गुरुचासन पद्मासने कमलासाय नमः। वामे नमः, वामे गुरवे नमः, दक्षिणे गणेशाय नमः, पश्चात् क्षेत्रपालाय नमः, अग्रजे पूजिते विष्णवे नारायणाय नमः, सम्मुखे महारुद्राय नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। अखण्ड मण्डलाकार व्याप्तं येन चराचर तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। शान्ताकारं भुजगशयनं पद्मनाभ सुरेश विश्वाधारं गगनसदृशं विश्वाधार गगन सदृशं। महादेव।